यत शक्तिर्नो देहि हे दातः मनस श्रद्धा भवेद्दुर्बलान् वैचलामः सुपथ मार्गेऽस्मिन् भ्रमवशोऽपि नु पापं भवेन्न अपहृतस्यादविद्यान्धकारः ज्ञानविद्याप्रकाशन्नो देहि दुश्चरित्रात् मुक्ता भवामः यत्किमपि देहि सज्जीवनं हि वैरो न स्याज्जनस्य जनेन भावना द्वेषवत्यो भवेन्न वैचलामः सुपथ मार्गेऽस्मिन् भ्रमवशोऽपि नु पापं भवेन्न यत् शक्तिर्नो देहि हे दातः मनस श्रद्धा भवेद्दुर्बलान् वैचलामः सुपथ मार्गेऽस्मिन् भ्रमवशोऽपि नु पापं भवेन्न चिन्तनन्न भवेत् किं गृहीतं मनसि न स्याद् किं नर्पितं हि सुभगकुसुमानि यच्छाम सर्वान् सर्वलोकं भवेदुपवनं हि करुणजलधाराधारे विसृष्ट स्यात्पवित्रं प्रतिकोणकर्णः वैचलामः सुपथ मार्गेऽस्मिन् भ्रमवशोऽपि नु पापं भवेन्न यत् शक्तिर्नु देहि हे दातः मनस श्रद्धा भवेद्दुर्बलान् वैचलामः सुपथ मार्गेऽस्मिन् भ्रमवशोऽपि नु पापं भवेन्न इतनी शक्ति हमें दे न दाता मन का विश्वास कमजोर होना हम चले नेक रस्ते पर हमसे भूल कर भी कोई भूल होना